अध्यात्मरामायणे सुन्दरकाण्डम्। प्रथमः सर्गः। श्रीमहादेव उवाच। शत्योजन्वितीर्न समुद्रं मकरालयम् लिलिङ्गेशुरानन्दसन्दोहो मारुतात्मजः ध्यात्वा रामः परात्मानमिदं वचनमब्रवीत्। पश्यन्तु वानराः सवे गच्छत् मा विहायसा अमोघं रामनिर्मुक्तं महाबाणमिवाखिलाः। पश्यामद्यैव रामस्य पत्नी जनकनन्दिनीम्। कृतार्थोः पुनः पश्यामि राघवम्। प्राणप्रयाणसमये यस्य नाम सकृत् स्मरन् नरस्तीर्त्वा भवोम्बोधिं पारं याति तत्पदम्। किन् पुनस्तस्य दूतोः तदङ्गार्गुलिमुद्रिकः तमेव हृदये ध्यात्वा लङ्घ्यामयल्पवारिधिम्। इत्युक्त्वा हनुमान् बाहु प्रसार्यायत्वाल्धे ऋजुग्रीवोर्ध्वदृष्टेः सन्नाकुञ्चित् पद्व्यः दक्षिणाभिमुखस्तूर्णः पुप्लुवेनिलविक्रमः। आकाशात् त्वरितं देवैर्वीक्ष्मानो जगाम सः दृष्टोऽनिलसुतदेवा गच्छत् वायुवेगतः। परीक्षणार्थ सत्त्वस्य वानरस्येदं ब्रुवन् गच्छत्येष महासत्त्वो वानरो वायुविक्रमः। लङ्का प्रवेष्टुं शक्तो वा न वा जानीमहे बलम्। एवं विचार्य नागाना मातरं सुरसाभिधाम्। अब्रवीयदेवतावृन्दः कौतूहलसमन्वितः गच्छ त्वं वानरेन्द्रस्य किञ्चिद्विघ्न समाचर। ज्ञात्वा तस्य बलं बुद्धिं पुनरेहि त्वरान्विता। इत्युक्ता सा ययो शीघ्रं हनुमद्विघ्नकारणात् आवृत्य मार्गं पुरतः स्थित्वा वानरमब्रवीत्। एहि मे वदन शीघ्रं प्रविशस्व महान्ते। देवैस्त्वं कल्पितो भक्ष्यः क्षुधासम्पीडितात्मनः। तामा हनुमान् मातरः रामस्य शासनात् गच्छामि जानकी द्रष्टुं पुनरागम्य सत्वरः। रामाय कुशलं तस्याः कथयित्वा त्वदान्नम् निवेक्ष्ये देहि मे मार्गं सुरसाय नमोऽस्तुते। इत्युक्ता पुनरिवाह सुरसा क्षुधिताम्यहम्। प्रविश्य गच्छ मे वक्त्र नो चैत्वा भक्षयाम्यहम्। इत्युक्तो हनुमानाहमुख शीघ्रं विदाय प्रविश्य वदन तेद्य गच्छामि त्वर्यान्वितः। इत्युक्त्वा योजनायां देहो भूत्वा पुरः स्थितः। दृष्ट्वा हनुमतो रूपः सुरसा पञ्चयोजनम्। मुख चकार हनुमान् द्विगुणरूपमादधत्। ततश्चकार सुरसा योजनाना च विंशतिम्। वक्त्र चकार हनुमास्त्रिंशद्योजनसम्मितम्। ततश्चकार सुरसा पञ्चाशद्योजनायतम्। वक्त्र तदा हनुमांस्तु बभूवाड्गुष्ठसन्निभः। प्रविश्य वदन तस्याः पुनरेत्य पुरः स्थितः। प्रविष्टो निर्गतोः ते वदन देवी ते नमः। एवं वदन्त दृष्ट्वा सा हनुमतमथब्रवीत्। गच्छ साधय रामस्य कार्यं बुद्धिमतां वर। देवैः सम्प्रेषिताः ते बल जिज्ञासुभिः कपे। दृष्ट्वा सीता पुनर्गत्वा रामः द्रक्ष्यसि गच्छ भोः। इत्युक्त्वा सा ययो देवलोकं वायुसुतः पुनः जगाम वायुमार्गेण गरुत्मानिव पक्षिराट्। समुद्रोऽप्याह मैनाकं मणिकाञ्चन पर्वतम्। गच्छत्येष महासत्त्वो हनुमान् मारुतात्मजः। रामस्य कार्यसिद्ध्यर्थ तस्य त्वं सचिवो भव। सग्रैरवर्धितो यस्मात् पुराहं सागरो भवम्। तस्यान्वये बभूवासो रामो दाशरथेः प्रभो। तस्य कार्यार्थ सिद्ध्यर्थ गच्छत्येष महाकपेः। त्वमुत्तिष्ठ जलायतु न त्वयि विश्रम्य गच्छतु। स तथेति प्रादुर्भूत जलमध्यान्महोन्नतः। नानामणिमयः शृङ्गैस्त्स्योपरि नराकृतेः। प्राह यान्तं हनूमत मैनाकोः महाकपे। समुद्रेण समादिष्ट शिवद्विश्रामाय मारुते। आगच्छामृतकल्पानि जग्ध्वा पक्वफलानि मे। विश्रम्यात्र क्षणः पश्चाद् गमिष्यसि यथा सुखम्। एवमुक्तोत्तन् प्राह हनुमान् मारुतात्मजः। गच्छतो रामकार्यार्थ भक्षणः मे कथ भवेत्। विश्रामो वा कथ मे स्याद् गन्तव्यं त्वरितं मया। इत्युक्त्वा स्पृष्टशिखरः कराग्रेण ययो कपेः। किञ्चिदूरगत्स्यास्य छायाग्रहो गृहीत। सिंहिका नाम सा घोरा जलमध्ये स्थिता सदा। आकाशगामिना छायामाक्रमयाकृष्य भक्षयेत्। तया गृहीतो हनुमांश्चिन्त्यामास वीर्यवान्। केनेदं मे कृत वेगरोधन विघ्नकारिणा। दृश्यते नैव कोऽप्यत्र विस्मयो मे प्रजायते। एवं विचित्य हनुमान्धो दृष्टिं प्रसारयत्। तत्र दृष्ट्वा महाकाया सिंहका घोररूपिणीम्। पपात सलिले तूर्ण पद्भयामेवाहन्दृशा। पुनरुत्प्लुत्य हनुमा दक्षिणाभिमुखो ययौ। ततो दक्षिणमासाद्य नानाफलद्रुमम्। नानापक्षिमृगाकीर्ण नानापुष्पलतावृतम्। ततो ददर्श नगर त्रिकूटाचलमूर्धनि। प्राकारैर्बहुभियुक्तं परिखाभिश्च सर्वतः।
प्रवेक्ष्यामि कथ लङ्कामिति चिन्ताप्रोभवत्। रात्रो वैक्ष्यामि सूक्ष्मोऽहं लङ्का रावणपालिताम्। एवं विचित्य तत्रैव स्थित्वा लङ्का जगाम सः। धृत्वा सूक्ष्म वपुर्द्वार प्रविवेश प्रतापवान्। तत्र लङ्कापुरी साक्षाद्राक्षसी वेशधारिणी। प्रविशन्त हनूं दृष्ट्वा लङ्का व्यतर्जयत्। कस्त्वं वानररूपेण मां नादृत्य लङ्किनीम्। प्रविश्य चोरवद्रात्रो किन् भवान् कर्तुमिच्छति। इत्युक्त्वा रोषताराक्षी पादेनाभिजघान तं। हनुमान्पि तां वाममुष्टिनवज्ञयाहनत्। तदैव पतिता भूमौ रक्तमुद्वमति भरिष्यम्। उत्थाय प्राह सा लङ्का हनूं महाबलिम्। हनुमन् गच्छ भद्रं ते जिता लङ्का त्वयाङ्ग। पुराहं ब्रह्मणा प्रोक्ता ह्यष्टाविंशतिपर्यये। त्रेतायुगे दाशरथी रामो नारायणव्ययः। जनिष्यते योगमाया सीता जनकवेश्मनि। भूभारहरणार्थाय प्रार्थितोऽयं मया क्वचित्। सभार्यो राघवो भ्रात्रा गमिष्यति महावनम्। तत्र सीता महामाया रावणोपहरिष्यति। पश्चाद्रामेण साचिव्यं सुग्रीवस्य भविष्यति। सुग्रीवो जानकी द्रष्टुं वानरान् प्रेषयिष्यति। तत्रैको वानरो रात्रावागमिष्यति तेन्तिकम्। त्वया च भर्त्सितः सोऽपि त्वां हनिष्यति मुष्टिना। तेनाहता त्वं व्यथिता भविष्यसि यदाङ्घे। तदैव रावणस्यातो भविष्यति न संशयः। तस्मात् त्वया जिता लङ्का जितं सर्वं त्वयाङ्घ। रावणातः पूर्वरे क्रीडाकाननमुत्तमम्। तन्मध्ये शोकनिका दिव्यपादपसङ्कुला। अस्ति तस्या महावृक्षः शिंशपानां मध्यगः। तत्रास्ते जानकी घोरराक्षसीभिः सुरक्षिता। दृष्ट्वैव गच्छ त्वरितं राघवाय निवेदय। धन्याहम्प्यद्य चिरा राघव स्मृतिर्ममासीद्भवपाशमोचिनी। तद्भक्तसङ्गोऽप्यति दुर्लभो मम प्रसीदता दाशरथेः सदा हृदि। उल्लिङ्घतेभ्यो पवनात्मजेन धरासुतायाश्च दशान्नस्य। पुष्पोर्वामाशी भुजश्च तीव्रं रामस्य दक्षाङ्गं तीन्द्रियस्य। इति श्रीमद्ध्यात्मरामायणे उमामहेश्वरसंवादे सुन्दरकाण्डे प्रथमः सर्गः। द्वितीयः सर्गः। श्रीमहादेव उवाच। ततो जगाम हनुमान् लङ्कां परं शोभनाम्। रात्रौ सूक्ष्मतनुर्भूत्वा बभ्रां परितः पुरीम्। सीतान्वेषणकार्यार्थी प्रविवेश नृपालयम्। तत्र सर्वप्रदेशेषु विविच्य हनुमान् कपेः। नापश्यत् जानकी स्मृत्वा ततो लङ्काभिभाषितम्। जगाम हनुमान् शीघ्रं शोकनिकाशुभाः। सुरपादपसंबाधा रत्नसोपान्वापिकाम्। नानापक्षिमृगाकीर्णा स्वर्णप्रासादशोभिताम्। फलैरानम्रशाखाग्रपादपैः परिवारिताम्। विचिव जानकी तत्र प्रतिवृक्षं मरुत्सुतः। ददर्शाबलिः तत्र चैत्यप्रासादमुत्तमम्। दृष्ट्वा विस्मयमापन्नो मनितम्बशतान्वितम्। समतीत्य पुनर्गत्वा किञ्चिदूर समारुतेः। ददर्श शिंशपावृक्षमत्यन्तनिबिच्छदम्। अदृष्टापमाकीर्ण स्वर्णवर्णविङ्गमम्। तन्मूले राक्षसी मध्ये स्थिता जनकनन्दिनीम्। ददर्श हनुमान् वीरो देवतामिव भूतले। एकवेणी कृशा दीना मलिनाम्बरधारिणीम्। भूमौ शयाना शोचति रामरामेति भाषिणीम्। त्रातार्नाधिगच्छतीमुपवास कृशा शुभा। शाखाच्छदमध्यस्थो ददर्श कपिकुञ्जरः। कृतार्थोः दृष्ट्वा जनकनन्दिनीम्। मयैव साधितं कार्यं रामस्य परमात्मनः। ततः किलकिलाशब्दो बभूवान्तःपुराबहे। किमयदिति सलीनो वृक्षपत्रेषु मारुतेः। आयात रावणः तत्र स्त्रीजनैः परिवारितम्। दशास्यं विंशतिभुज नीलाञ्जनचयोपमम्। दृष्ट्वा विस्मयमापन्नः पत्रखण्डेष्वलियत्। रावणो राघवेनाशु मरण मे कथ भवेत्। सीतार्थमपि नायाति रामः किं कारणः भवेत्। इत्येव चिन्तनित्यं राममेव सदा हृदि। तस्मिन् दिने परारो रावणो राक्षसाधिपः। स्वप्ने रामेण सन्दिष्टः कश्चिदागत्य वानरः। कामरूपधरः सूक्ष्मो वृक्षाग्रस्थनुपश्यति। इति दृष्ट्वाद्भुतस्वप्न स्वात्मनेवानुचित्य सः। स्वप्नः कदाचित् सत्यः स्यादेवं तत्र करोम्यहम्। जानकी वाक्श्रैर्विद्ध्वा दुःखिता नितरामहम्। करोमि दृष्ट्वा रामाय निवेदयतु वानरः। इत्येव चिन्तन् सीता समीपं गमद्रुतं। नूपुराणा किङ्किणीना श्रुत्वा शिञ्जितं गना। सीता भीता लीयमाना स्वात्मन्येव सुमध्यमा। अधोमुख्यश्रुनयना स्थिता रामार्पितान्तरा। रावणोऽपि तदा सीतामालोक्याः सुमध्यमे। मा दृष्ट्वा किन् वृथा सुभ्रू स्वात्मन्येव विलीयसे। रामो वञ्चराना हे मध्ये तिष्ठति सानुजः।
कदाचिदृश्यते कैश्चित् कदाचिनैव दृश्यते। मया तु बहुधा लोकाः प्रेषितस्य दर्शने। न पश्यन्ति प्रयत्नेन वीक्षमाणाः समततः। किं करिष्यसि रामेण निःस्पृहेण सदा त्वयि। त्वया सदालिङ्गितोऽपि समीपस्थोऽपि सर्वदा। हृदयस्य न च स्नेहत्वि रामस्य जायते। त्वत्कृतान् सर्वभोगांश्च त्वद्गुणान्पि राघवः। भुञ्जान्पि न जानाति कृतघ्नो निर्गुणोऽधमः। त्वमानीता मया साध्वी दुःखशोकसमाकुला। इदानीमपि नायाति भक्तिहीनः कथव्रजेय। निःसत्त्वो निर्ममो मानी मूढ पण्डितमानवान्। नराधमः त्वद्विमुख किं करिष्यसि भामिनी। त्वयतीव समासक्तं मा भजस्वासुरोत्तमम्। देवगन्धर्वनागाना यक्षकिन्नर्योषिताम्। भविष्यसि नियोक्त्री त्वं यदि मा प्रतिपद्यसे। रावणस्य वचः श्रुत्वा सीतामर्षसमन्विता। उवाचाधोमुखी भूत्वा निधाय तृन्मन्त्रे। राघवा बिभ्यता नून भिक्षुरूपं त्वया धृतम्। रहिते राघवाभ्या त्वं शुनीव हविर्ध्वरे। हृत्वांसि मा नीच तत्फल प्राप्स्यसे चिरात्। यदा रामशराघात् विदारित्वपुर्भवान्। ज्ञास्यसे मानुष्य राम गमिष्यसि यमान्तिकम्। समुद्रं शोषयित्वा वा शरैर्बध्वात् वारिधिम्। हन्तु त्वा समरे रामो लक्ष्मणेन समन्वितः। आगमिष्यत्यसन्देहो द्रक्ष्यसे राक्षसाधम्। त्वा सपुत्रं सहबलं हत्वा नेष्यति मापुरम्। श्रुत्वा रक्षः पतिः क्रुधो जानक्याः परुषाक्षरम्। वाक्यं क्रोधसमाविष्टः खड्गमुद्यम्य सत्वरः। हन्तु जनकराजस्य तन्या ताम्रलोचनः। मन्दोदरी निवार्याः पतिन् पतिहिते रता। त्यजेना मानुषी दीना दुःखिता कृपणा कृशाम्। देवगन्धर्वनागाना बह्व्यः सन्ति वराङ्गनाः। त्वामेव वर्यन्त्युच्चैरमदन्तविलोचनाः। यथा मे वशगा सीता भविष्यति सकामना। तथा यद्ध्वं त्वरितं तर्जनादरनादिभे। द्विमासाभ्यन्तरे सीता यदि मे वशगा भवेत्। तदा सर्वसुखोपेता राज्यं भोष्यति सा मया। यदि मासद्व्यादूर्ध्वं मच्छय्या नाभिनन्दति। तदा मे प्रात्राशाय हत्वा कुरुत मानुषीम्। इत्युक्त्वा प्रययो स्त्रीभिः रावणोतः पुरालयम्। राक्षस्यो जानकीमेत्यभीषयन्त्यः स्वतर्जनैः। तत्रैका जानकीमाह यौवन्ते वृथा गतम्। रावणेन समासाद्य सफल तु भविष्यति। अपरा चाहकोपेन किन् विलम्बेन जानकी। इदानी छेद्यतां विभज्य च पृथक् पृथक्। अन्या तु खड्गमुद्यम्य जानकी हन्तुमुद्यता। अन्या करालवदना विदारयास्यमभीषयत्। एवं ता भीषयन्तीस्ता राक्षसीर्विकृताननाः। निवार्य त्रिजटा वृद्धा राक्षसी वाक्यमब्रवीत्। ततोऽब्वीत् दशग्रीवो राक्षसीर्विकृताननाः। शृणुध्वं दुष्टराक्षस्यो मद्वाक्यं वो हितं भवेत्। न भीषयध्वं रुदति नमस्कुरुत जानकीम्। इदानीमेव मे स्वप्ने रामः कमललोचनः। आरुह्यराओत् शुभ्रं लक्ष्मणेन समागतः। दग्ध्वा लङ्कोपुरी सर्वां हत्वा रावणमाहवे। आरोप्य जानकी स्वाट्के स्थितो दृष्टो मूर्धनि। रावणो गोम्यहृदे तैलाभ्यक्तो दिगंबरः। अगाहत्पुत्रपौत्रैश्च कृत्वा वदन्मालिकाम्। विभीषणस्तु रामस्य सन्निधौ हृष्टमानसः। सेवा करोति रामस्य पाद्यो भक्तिसंयुतः। सर्वथा रावण रामो हत्वा सकुलमञ्जसा। विभीषणायाधिपत्यं दत्त्वा सीता शुभान्नम्। अंके निधाय स्वपुरी गमिष्यति न संशयः। त्रिजटाया वचः श्रुत्वा भीतस्ता राक्षसस्त्रियः। तूष्णीमासंस्तत्र तत्र निद्रावशमुपागताः। तर्जिता राक्षसीभिः सा सीता भीतातिविह्वला। त्रातार्नाधिगच्छति दुःखेन परिमूर्च्छिता। प्रभाते भक्षयिष्यन्ति राक्षस्यो मा न संशयः। इदानीमेव मरणं केनोपायेन मे भवेत्। एवं सुदुःखेन परिप्लुता सा विमुक्तकण्ठं रुदति चिरा। आलम्ब शाखा कृतनिश्चया मृतो न जानति कश्चिदुपायं गना। इति श्रीमद्ध्यात्मरामायणे उमामहेश्वर संवादे सुन्दरकाण्डे द्वितीयः सर्गः। तृतीयः सर्गः। श्रीमहादेव उवाच। उद्बन्धनं वा मोक्ष्ये शरीर राघवं विना। जीवितेन फल किं स्यान्मयं रक्षोऽधिमध्यतः। दीर्घा वेणी ममात्यर्थमुद्बन्धाय भविष्यति। एवं निश्चितबुद्धिं तामर्नायात् जानकीम्। विलोक्य हनुमान् किञ्चिद्विचार्य तद्भाषत। शनैः शनैः सूक्ष्मरूपो जानक्याः श्रोत्रगं वचः। इक्ष्वाकुवंशसम्भूतो राजा दशरथो महान्। अयोध्याधिपतिस्य चत्वारो लोकविश्रुताः।
पुत्रा देवसमाः सवे लक्षणैरुपलक्षिताः रामश्च लक्ष्मणश्चैव भरतश्चैव शत्रुः ज्येष्ठो रामः पितृर्वाक्याद्दण्डकारण्यमागतः लक्ष्मणेन सह भ्रात्रा सीतया भार्यया सह उवास गौतमी तीरे पंचट्या महाम्नाः तत्र नीता महाभागा सीता जनकनंदिनी रहिते रामचंद्रेण रावणेन दुरात्मना ततो रामोति दुखोतो मार्गमानोत जानकीं जटायुष पक्षिराजं पश्यत् पतितं भुवि तस्मै दत्त्वा दिवं शीघ्रमृष्मुखमुपागमत् सुग्रीवेण कृता मैथिली रामस्य विदितात्मनः तद्भयाहारिणः हत्वा वालिन् रघुनन्दनः राज्येऽभिषिच्य सुग्रीवं मित्रकार्यं चकार सः सुग्रीवस्तु समानाय वानरान् वानरप्रभो प्रेषयामास परितो वानरान् परिमार्गणे सीतायस्तत्र चेकोह सुग्रीव सचिवो हरिः सम्पातिवचनात् शीघ्रमलङ्घर्य शत्योजनिम् समुद्रं नगरी लंका विचिव जानकी शुभा शनैर्शोकनिका विचिव शिंशपात्रुम् अद्राक्ष जानकीमत शोचती दुख संप्लुता रामस्य महिषी देवी कृतकृत्योऽहमागतः इत्युक्तोपरामात् मारुतिर्बुद्धिमत्तरः सीता क्रमेण तत्सर्वं श्रुत्वा विस्मयमाययो किमिदं मे श्रुतव्योम्नि वायुना समुदीरितं स्वप्नो वा मे मनोभरान्ति यदि वा सत्यमेव तत् निद्रा में नास्ति दुःखेन जानम्येत कुतो ब्रह्मः येन मे कर्णपीयूषं वचन समुदीरितं सदृश्यता महाभागः प्रियवादी ममाग्रतः श्रुत्वा तज्जानकीवाक्यं हनुमान् पत्रखण्डतः अवतीर्य शनैः सीतापुरतः संवस्थितः कल्विङ्ग प्रमाणार्घो रक्तायः पीतवानरः ननाम शनकैः सीता प्राञ्जलिः पुरतः स्थितः दृष्ट्वा तं जानकी भीता रावणोऽयमुपागतः मां मोहयतु मायातो मायया वानराकृतेः इत्येव चिन्तित्वा सा तूष्णीमासीद्धोमुखी पुनर्प्याहता सीता देवी यत्त्वं विशंसे नाह तथाविधो मात्स्त्यज शंका मयि स्थिताम् दासोऽहं कौसलेन्द्रस्य रामस्य परमात्मनः सचिवोऽहं हरीन्द्रस्य सुग्रीवस्य शुभप्रदे वायोः पुत्रोऽहं खिलप्राणभूतस्य शोभने तच्छ्रुत्वा जानकी प्राह हनूं कृताञ्जलिम् वानराणां मनुष्याणां संगति घटते कथम् यथा त्वं रामचन्द्रस्य दासोऽहमिति भाष्ये तामाह मारुतिः प्रीतो जानकी पुरतः स्थितः ऋष्मुकमगाद्रामः शबर्या नोदितः सुधीः सुग्रीवो ऋष्मुकस्थो दृष्ट्वान् रामलक्ष्मणौ भीतो मा प्रेषयामास ज्ञातो रामस्य हृद्गतम् ब्रह्मचारिव पुरधृत्वा गतोः रामसन्निधिं ज्ञात्वा रामस्य सद्भावस्कन्धोपरि निधायतो नीत्वा सुग्रीवसामीप्यं सख्यं चाकर्वं तयोः सुग्रीवस्य हृता भार्या वालिना तं रघूत्मः जघानकेन बाणेन ततो राज्येभयशेचयत् सुग्रीवं वानराणां सप्रेषयामास वानरान् दिग्भयो महाबला वीरान् भवत्याः परिमार्गणे अश्रुभिः पूर्णनयना चिन्तयन्तीदं ब्रवीत् गच्छत् राघवो दृष्ट्वा मां हासत्सादरम् त्वयि कार्यं शेषमे स्थितं मारुतनन्दन ब्रूहि मे कुशलं सर्वं सीतायै लक्ष्मणस्य च अङ्गोलीयकमेतन्मे परिज्ञानार्थमुत्तमम् सीतायै दीयता साधु मन्नामाक्षरमुद्रितम् इत्युक्त्वा प्रददौ मह्यं कराग्राङ्गोलीयक्रम् प्रयत्नेन मयानि देवी पश्यार्गोलीयक्रम् इत्युक्त्वा प्रददौ देव्यै मुद्रिका मारुतात्मजः नमस्कृत्य स्थितो दुराबधाञ्जलिपुटो हरिः दृष्ट्वा सीता प्रमुदिता रामनामार्किता तदा मुद्रिका शिरसा धृत्वा स्रवदानन्दनेत्रजा कपे मे प्राणदाता त्वं बुद्धिमानसि राघवे भक्तोऽसि प्रियकारी त्वं विश्वासोऽस्ति तवैव हे नो चैन्मसनिधिं चानयं पुरुषं प्रेषयेटथम् हनुमन् दृष्टमखिल मम दुःखादिका त्वया सर्वं कथय रामाय यथा मे जायते दया मा सद्व्यावधि प्राणाः स्थास्यन्ति मम सतम् नागमिष्यति चेद्रामो भक्षयिष्यति मा खलः अतः शीघ्रं कपीन्द्रेण सुग्रीवेण समन्वितः वानरानीकपैः सार्धं हत्वा रावणमाहवे सपुत्रं सबलं रामो यदि मा मोचयेत् प्रभो तस्य सदृश वीर्यं वीरवर्ण्यवर्णितं यथा मा तार्येद्रामो हत्वा शीघ्रं दशान्नम् तथा यतस्व हनुमन् वाचा धर्मं वाप्नुहि हनुमान्पि तामाह देवी दृष्टो यथा मया रामः सलक्ष्मणः शीघ्रमागमिष्यति सायुधः सुग्रीवेन ससैन्येन हत्वा दशमुख बलात् समानेष्यति देवी त्वां योध्या नात्र संशयः
तमाह जानकी रामः कथ वारिधिमार्तम् तीर्वायास्यत्यम्यात्मा वानरानीकपः सः हनुमानः मे स्कन्धावारुह्य पुरुषौषभौ आयास्यतः ससैन्यश्च सुग्रीवो वानरेश्वरः विहाय क्षणेनैव तीर्त्वा वारिधिमार्तम् निर्दहिष्यति रक्षौघांस्त्वकृते नात्र संशयः अनुज्ञा देहि मे देवी गच्छामि त्वर्यान्वितः द्रष्टुं रामः सह भ्रात्रा त्वर्यामि तवान्तिकम् देवी किञ्चिद्भिज्ञान्न देहि मे येन राघवः विश्वसेन्मा प्रयत्नेन ततो गन्ता समुत्सुकः ततः किञ्चिद्विचार्यात् सीता कमल्लोचना विमुच्य केशपाशान्ते स्थितं चूडामणिं ददौ अनन् विश्वसेद्रांस्त्वा कपीन्द्र सलक्ष्मणः चित्रकूटगिरौ पूर्वमेघ रहसि स्थितः मदङ्के शिर आधाय निद्राति रघुनन्दनः ऐन्द्रः काकस्तदागत्य नखैस्तुण्डं चास्कृत मत्पादार्गुष्ठमारक्तं विददारमिशाशया ततो रामः प्रबुध्यात् दृष्ट्वा पादं कृतवृणिं केन भद्रे कृत चैतद्विप्रियं मे दुरात्मना इत्युक्त्वा पुरतोपश्यद्वायसं मा पुनः पुनः अभिद्रवन्त रक्ताक्तनखतुण्डं चुकोपः त्रिन्मैकमुपादाय दिव्यास्त्रिणाभियोज्य तत् चिक्षेपलील्या रामो वायसोपरि तज्ज्वलिन् अभ्यद्रवद्वायसश्च भीतो लोकाभ्रमन् पुनः इन्द्रब्रह्मादिभिश्चापि न शक्यो रक्षितुं तदा रामस्य पाद्योर्ग्रेपद्भीत्या दयानिधे शरणागतमालोक्य रामस्तमिदमब्रवीत् अमोघमेदस्त्रं मे दवैकौशिमितो व्रज सव्यं दत्त्वा गतः काक एवं पौरुषवान्पि उपेक्षित किमथ मामिदानी सोऽपि राघवः हनुमान्पि तामाह श्रुत्वा सीतानुभाषितं देवी त्वां यदि जानाति स्थितामत्र रघूत्मः करिष्यति क्षणाद् भस्म लङ्का राक्षसमण्डिताम् जानकी प्राह तन्वत्स कथ त्वं योत्स्यसे सुरः अतिसूक्ष्मः पुसवे वानराश्च भवादृशाः श्रुत्वा तद्वचन देव्यै पूर्वरूपं दर्शयत् मेरुमन्दसङ्काशं रक्षोगणविभीषणं दृष्ट्वा सीता हनुमन्त महापर्वतसन्निभम् हर्षेण महतविष्टा प्राह तन्कपिकुञ्जम् समर्थोऽसि महासत्त्व द्रक्ष्यन्ति त्वां महाबलिम् राक्षस्यस्ते शुभः पन्था गच्छ रामान्तिकं द्रुतम् बुभूषितः कपिः प्राह दर्शनात् पारणमम् भविष्यति फलैः सर्वैस्तव दृष्टौ स्थितर्हि मे ततः प्रस्थापितो गच्छत् जानकी प्रणिपत्य सः किञ्चिदूरमथो गत्वा स्वात्मनेवावचिन्तयत् कार्यार्थमागतो दूतः स्वामिकार्याविरोधतः अन्यत् किञ्चिदसम्पाद्य गच्छत्यद्धम् एव सः अतोह किञ्चिद्यच् कृत्वा दृष्ट्वाथ रावणम् सम्भाष्य च ततो रामदर्शनार्थ व्रजामयहम् इति निश्चित्य मनसा वृक्षखण्डः महाबलः उत्पाट्याशोकनिका निर्वृक्षां करोत् क्षणात् सीताश्रेणग त्यक्त्वा वनशून्यं चकार सः उत्पाट्यन्त विपिन दृष्ट्वा राक्षसयोषितः अभिज्ञानार्थमनच वदामि तव सुव्रत अप्रच्छ जानकी कोसौ वानराकृतिरुद्भटः जानक्युवाच भवत्य एव जानन्ति माया राक्षसनिर्मिताम् नामेन विजानामि दुःखशोकसमाकुला इत्युक्तास्त्वरितं गत्वा राक्षस्यो भयपीडिताः हनूमता कृत सर्वं रावणाय न्यवेदयन् देव कश्चिन्महासत्त्वं वानराकृतिदेहभूत सीतया सह सम्भाष्य ह्यशोकनिका क्षणात् उत्पाट्य चैत्यप्रासादं बभञ्जामितविक्रमः प्रासादरक्षिणः सर्वान् हत्वा तत्रैव तस्थिवान् तच्छ्रुत्वा तूर्णमुथाय वनभङ्गं महाप्रियम् किङ्क्रान् प्रेषयामास नियुत राक्षसाधिपः निभग्नचैत्यप्रासादप्रथमान्तरसंस्थितः हनुमान् पर्वताकारो लोहस्तम्भकृतायुधः किञ्चिलार्गूलचलनो रक्तायो भीषणाकृतेः आपतन्त महासिंह राक्षसाना ददर्श सः चकार सिंहनाद च श्रुत्वा ते मुमुहुर्भृशम् हनुमन्तमथो दृष्ट्वा राक्षसा भीषणाकृतिम् निर्जघनुर्विविधास्त्रौघैः सर्वराक्षसघातिनम् तत् उत्थाय हनुमान् मुद्गरेण समततः निष्पिपेश क्षणादेव मशकानिव्यूथपः निहतान् किङ्क्रान् श्रुत्वा रावणः क्रोधमूर्च्छितः पंचसेनापतींस्तत्र प्रेषयामास दुर्मदा हनुमान्पि तान् सर्वालोहस्तम्भेन चाहनत् ततः क्रुधो मन्त्रिसुतान् प्रेषयामास सप्तसः आगतान्पि तान् सर्वान् पूर्ववद्वानरेश्वरः क्षणानिशेषतो हत्वा लोहस्तम्भेन मारुते पूर्वस्थानमुपाश्रित्य प्रतीक्षन् राक्षसान् स्थितः ततो जगाम बलवान् कुमारोषः प्रतापवान् तमुपपात हनुमान् दृष्ट्वा काशे समुद्गरः
गगनाद्वृतो मूर्धनि मुद्गरेण व्यताडयत् तथेयुक्तः स जानक्या भक्षयित्वा फलकपे हत्वा तं निःशेषं बलं सर्वं चकार सः। ततः श्रुत्वा कुमारस्य वधं राक्षसपुर्गवः क्रोधेन महताविष्ट इन्द्रजेतारमब्रवीत् पुत्र गच्छाम्यहं तत्र यत्रास्ते पुत्रः रिपो हत्वा तमथवा बद्ध्वा अन्यष्यामि तेनतिकम्। इन्द्रजित्पितरं प्राह त्यज शोकं महान्ते मयि स्थिते किमथ त्वं भाष्ये दुःखितं वचः बद्धोनेष्ये द्रुत तात वानर ब्रह्मपाशतः। इत्युक्त्वा रथमारुह्य राक्षसैर्बहुभिवृतः जगाम वायुपुत्रस्य समीप वीरविक्रमः। ततोऽतिगजितं श्रुत्वा स्तम्भमुद्यम्य वीर्यवान् उत्पपात नभोदेश गरुत्मानिव मारुते ततो भ्रमन्त नभसि हनूम शिलीमुखः विद्ध्वा तस्य शिरोभागमिषुभिश्चाष्टभिः पुनः हृदयं पादुग्लं षड्भिरिकेन वाल्धीं भेदत्वा ततो घोर सिंहनादमथाक्रोध। ततोतिहर्षादहनुमान् स्तम्भमुद्यस्य वीर्यवान् जघान सारथी साश्वं रथ चाचूर्णयत् क्षणात्। ततोऽन्यं रथमादाय मेघनादो महाबलः शीघ्रं ब्रह्मास्त्रमादाय बद्ध्वा वानरपोङ्गवं निनाय निकट राज्ञो रावणस्य महाबलः यस्य नाम सततं जपन्ति ये ज्ञानकर्मकृत बन्धन क्षणात् सद्य एव परिमुच्य तत्पदं यान्ति कोटिर्विभासुर्शिवम्। तस्यैव रामस्य पदाम्बुजं सदा हृत्पद्ममध्ये सुनिधाय मारुते सदैव निर्मुक्त समस्तबन्धनः किं तस्य पाशैरित्रैश्च बन्धनः एक। इति श्रीमद्ध्यात्मरामायणे उमामहेश्वरसंवादे सुन्दरकाण्डे तृतीयः सर्गः। चतुर्थः सर्गः। श्रीमहादेव उवाच यान्तं कपीन्द्रं धृतपाशबन्धन विलोक्यन्त नगर विभीतवत् अताडन्मुष्टितलः सुकोपनाः पौराः समन्तादनुयान्त ईक्षितुम् ब्रह्मास्त्रमेन क्षणमात्रसंगमः कृत्वा गतब्रह्मरेण सत्वरम् ज्ञात्वा हनुमानपि फल्गुरजुभि धृतो ययो कार्यविशेषगौरवात् सभान्तरस्थस्य च रावणस्य तन्पुरो निधाय बलारिजिद्दा बधो मया ब्रह्मरेण वानरः समागतोनेन हता महासुराः यद्युक्तं त्रार्य विचार्य मन्त्रिभिः अविधीयतामेष न लौकिको हरिः। ततो विलोक्याः स राक्षसेश्वरः प्रहस्तमग्रे स्थितमञ्जनाद्रिभम् प्रहस्त पृच्छेनमसौ किमागतः किमत्र कार्यं कुत एव वानरः वन किमत् सकलं विनाशितं हताः किमथ मम राक्षसा बलात्। ततः प्रहस्तो हनुमन्तमादरात् पप्रच्छ केन प्रहितसि वानर भयं च ते मास्तु विमोक्ष्यसे मया सत्यं वज्ज्वाखिलराजसन्निधौ। ततोतिहर्षात् पवनात्मजो रिपुं निरीक्ष्य लोकत्रकण्टकासुरं वक्तुं प्रचक्रे रघुनाथ सख्तान् क्रमेण राम मनसा स्मरन्मुहुः। शृणु स्फुट देवगणाद्यमित्र हे रामस्य दूतोऽहं शेषहृत्स्थिते यस्याखिलेशस्य हृताधुना त्वया भार्या स्वनाशाय शूनेव सद्वे स राघवोऽभ्येत्य मतङ्गपर्वतन् सुग्रीवमैत्रीमण्डलस्य सन्निधौ कृत्वैकबाणेन निहत्य वालिन् सुग्रीवमेवाधिपतिं चकारताम्। स वानराणामधिपो महाबली महाबलवानरयूथकोट्भे रामेण सार्धं सह लक्ष्मणेन भोः प्रवर्षनेमश्युतोऽतिष्ठते संचोदितस्तेन महाहरीश्वराधरासुता मार्गयुतुं दिशो दश। तत्रामेकः पवनात्मजः कपिः सीता विचिव शङ्कः समागतः दृष्टा मया पद्मपलाशलोचना सीता कपितवाद्विपिन विनाशितम् दृष्ट्वा ततोऽहं रभसा समागतान् मा हन्तुकामादृतचापसायका मया हतास्ते परिरक्षितं वपु प्रियो हे देहोखिलदेहिना प्रभो ब्रह्मास्त्रपाशेन निबध्य मा ततः समागमन्मेघनीनादनामकः स्पृष्ट्वैव मा ब्रह्मवर प्रभावतः त्यक्त्वा गत्सर्वमवैमि रावण तथाप्यः बध इवागतो हितः प्रवक्तुकौमः करुणारसार्द्रधिः विचार्य लोकस्य विवेक्तो गतिं न राक्षसी बुद्धिमुपैहि रावण दैवी गतिं संसृतिमोक्षहेतुकी समाश्रयात्यन्थहिताय देहिनः। त्वं ब्रह्मणो ह्युतवंशसम्भवः पौलस्त्यपुत्रोऽसि कुबेरबाधवः देहात्मबुद्ध्यापि च पश्य राक्षसो नास्यात्मबुद्ध्या किमु राक्षसो नहे शरीरबुद्धीन्द्रियदुःखस्ततेः न तेन च त्वं तव निर्विकारतः अज्ञानहेतोश्च तथैव संस्तेः असत्त्वमस्याः स्वपतो हि दृश्यवत् इदं तु सत्यं तव नास्ति विक्रिया विकारहेतुर्न च ते द्वयत्वतः यथा नभः सर्वगत न लिप्यते तथा भवान् देहगतपि सूक्ष्मकः
देहेन्द्रिय प्राण शरीर संगतः त्वात्मेति बुद्ध्वाखिलबन्ध भाग भवेत् चिन्मात्र में हम जो हम अक्षरों ह्यानंद भावोहमिति प्रमुच्यते देहोप्यनात्मा पृथिवी विकार जो न प्राण आत्मानिल अश एव सह मनोप्यंकार विकार एव नो न चापी बुद्धिः प्रकृतेर्विकार जा आत्मा चिदानंद म्यो विकारवान देहादिसंघाव्यतिरिक्त ईश्वरः निरंजनो मुक्त उपाधितः सदा ज्ञातवैवमात्मान्मितो विमुच्यते अतो मात्यंतिकमोक्ष साधन वक्ष्ये शृणुष्वाहितो महामते विष्णो ही भक्ते सुविशोधन धियः ततो भवे ज्ञानतीव निर्मलिम विशुद्ध तत्वानुभवो भवे ततः सम्यग्विदिवा परम पदम व्रजेय अतो भजस्वाद्य हरि रमापतिन रामा पुराण प्रकृतेः परम विभो विसृज्य मौर्ख्यम हृदि शत्रुभावना भजस्व राम शरणागत प्रियम सीता पुरस्कृत्य सपुत्र बाधवो राम नमस्कृत्य विमुच्यसे भयात् राम परात्मानुभावन जनो भक्त्या हृदिस्थ सुखरूपम द्व्यम कथ परम तीरम वापनुया जनो भवोम्बुधेर्दुखतरंगमालिनः नो चैत्वमज्ञानमयेन वह्निना ज्वलत्मात्मान्मरक्षितारिवत् नयस्युधोधः स्वकृतैश्च पाठक्यः विमोक्षशंका न च ते भविष्यति श्रुत्वामृतास्वादस्मान्भाषितं तद्वायुसूनोर्दशकन्ध्रोऽसुरः अमृष्मानोतिरुषा कपीश्वर जगाद रक्तान्तविलोचनो ज्वलन् कथ ममाग्रे विलप्से भी त्वत्प्लवङ्गमानां धमोऽसि दुष्टधीः क अश्रामः कतमो वनेचरो निहन्मि सुग्रीवयुत नराधमम् त्वा चाद्य हत्वा जनकात्मजा ततो निहन्मि राम सहलक्ष्मणः ततः सुग्रीवमग्रे बलिन् कपीश्वर सवानर हन्म्यचिरेण वानर श्रुत्वा दशग्रीवः च स मारुतेः विवृद्धकोपेन दहन्निवासुर्म न मे समा रावणकोट्योधम रामस्य दासोऽहं पारविक्रमः श्रुत्वातिकोपेन हनूमतो वचो दशाननो राक्षसमेवमब्रवीत् पार्श्वे स्थितं मारखण्डशः कपिन् पश्यन्तु सर्वेसुरमित्रबान्धवाः निवारामास्ततो विभीषणो महासुरसायुधमुद्यतं वधे राजन् वधाहो न भवेऽर्थञ्चन प्रतापयुक्तः परराजवानरः हतैस्मिन् वानरे दूते वार्ता को वा निवेदेत रामाय त्वं यमुद्दिश्य वधाय समुपस्थितः अतो वत्सम किञ्चिद्यचितय वानरे सचिह्नो गच्छतु हरियं दृष्ट्वा यास्यति द्रुतं रामः सुग्रीवसहितस्ततो युद्धं भवेत्व विभीषणः च श्रुत्वा रावणोऽप्येतदब्रवीत् वानराणां हि लार्गूले महामानो भवे किल अतो वस्त्रायभिः पुच्छं वेष्टयित्वा प्रयत्नतः वह्निना योजयित्वैन् भ्रामयित्वा पुरभितः विसजत् पश्यन्तु सवे वानरयूथपाः तथेति शृण्पटैश्च वस्त्रैरन्यैर्नेक्षः तैलाक्तर्वेष्ट्यामासुरलार्गूल मारुतर्द्रिम् पुच्छाग्रे किञ्चिदिन्द्लं दीपयित्वाथ राक्षसाः रज्जुभिः सुदृढबद्ध्वा धृत्वा तन् बलिनोऽसुराः समन्ताद्भरामामासुश्चोरोऽयमिति वादिनः तुरैघोषैघोषयन्तस्ताद्यन्तो मुहुर्मुहुः हनूमतापि तत्सर्वं सोढः किञ्चिचिकीर्षुना गत्वा तु पश्चिमद्वारसमीप तत्र मारुतेः सूक्ष्मो बभूव बन्धेभ्यो निःसृतः पुनर्प्यसौ बभूव पर्वताकारस्तत् उत्प्लूत्य गोपुरम् तत्रैकस्तम्भमादाय हत्वा तान् रक्षिणः क्षणात् विचार्य कार्यशेषः स प्रासादाग्रागृहागृहम् उत्प्लूत्योप्लूत्य सन्दीप्तपुच्छेन महता कपेः ददाह लङ्कामखिलां साट्प्रासादतोरणाम् हा तात पुत्र नाथेति क्रन्दमानाः समततः व्याप्ताः प्रासादशिखरेऽप्यारूढा दैत्ययोषितः देवता इव दृश्यन्ते पतन्त्यः पावकेऽखिलाः विभीषणगृहं त्यक्त्वा सर्वं भस्मीकृतपुरम् तत् उत्प्लूत्य जलधौ हनुमान्मारुतात्मजः लार्गूलमज्जयितवान्तः स्वस्थचित्तो बभूव सः वायोः प्रियस्खिवाच सीतया प्रार्थितनलः न ददाह हरेः पुच्छं बभूवात्यन्तशीतलः अनामसंस्मरन्भूतसमस्तपापाः तापत्रयान्लम्पिः तरन्ति सद्यः तस्यैव किं रघुवस्य विशिष्टदूतः सन्त्यप्यते कथं सौ प्रकृतान्लेन इति श्रीमद्ध्यात्मरामायणे उमामहेश्वरसंवादे सुन्दरकाण्डे चतुर्थः सर्गः पञ्चमः सर्गः श्रीमहादेव उवाच ततः सीता नमस्कृत्य हनुमान्विदवच आज्ञापयतु मां देवी भवती रामसन्निधिं गच्छामि रामस्त्वा द्रष्टुमागमिष्यति सानुजः इत्युक्त्वा त्रिः जानकी मारुतात्मजः प्रणम्य प्रस्थितो गन्तुमिदं वचनमब्रवीत् देवी गच्छामि भद्रं ते तूर्न द्रक्ष्यसि राघवम् लक्ष्मणः च ससुग्रीवं वानरायुधकोटभयः
ततः प्राह हनूम जानकी दुःखकर्षिता त्वां दृष्ट्वा विस्मृत दुःखमिदानी त्वं गमिष्यसि इतः परं कथ वर्ते रामवार्ता श्रुति विना। मारुतिरुवाच यदेव देवी मे स्कन्धमारोह क्षणमात्रतः रामेण योजिष्यामि मनसे यदि जानकी। सीतोवाच रामः सागरमाशोष्य बद्ध्वा वा शरपञ्जरः आगत्य वानरः सार्धं हत्वा रावणमाहवे मा नयदि रामस्य कीर्तिर्भवति शाश्वती अतो गच्छ कथचापि प्राणाः सन्धारयाम्यहम् इति प्रस्थापितो वीरः सीतया प्रणिपत्य ताम् जगाम पर्वतस्याग्रे गन्तुं पारं महोदधे तत्र गत्वा महासत्वः पादाभ्यां पीड्यन् गिरिम् जगाम वायुवेगेन पर्वतश्च महीतलिम् गतो महिस्मानत्वं त्रिंशद्योजन्मुच्छरितः मारुतिगगनान्तस्थो महाशब्दं चकार सः तं श्रुत्वा वानराः सवे ज्ञात्वा मारुतिमागतम् हर्षेण महतविष्टाः शब्दं चक्रुर्महोस्वनम् शब्देनैव विजानीमः कृतकार्यः समागतः हनुमानेव पश्यध्वं वानरा वानरर्षभम् एवं ब्रुवत्सु वीरेषु वानरेषु स मारुतेः अवतीर्य गिरेर्मूर्धनि वानरनिदमब्रवीत् दृष्टा सीता मया लङ्का धर्षिता च सकान्ना सम्भाषितो दशग्रीवस्ततोः पुनरागतः इदानीमेव गच्छामो रामसुग्रीवसन्निधिम् इत्युक्ता वानराः सवे हर्षेणालिङ्ग्य मारुतिम् कैचिचुचुम्बुर्लार्गूल ननृतु कैचिदुत्सुकाः हनूमता समेतस्ते जग्मु प्रस्रवन् गिरिम् गच्छतो ददृशु वीरावन् सुग्रीवरक्षितम् मधुसंज्ञं तदा प्राहुर्गदं वानर्षभाः क्षुधिताः स्मो वयं वीरदेहनुज्ञामहान्ते भक्षयामः फलान्यद्य पिबामोऽमृतवन्मधु सन्तुष्टा राघवं द्रष्टुं गच्छामोऽद्य सानुजम् अन्गद उवाच हनुमा कृतकार्योऽयं पिबते तत्प्रसादतः जक्ष्ध्वं फलमूलानि त्वरितं हरिसत्माः ततः प्रविश्य हर्य पातुमार्भिरे मधु रक्षिणस्तान्नादृत्य दधिवक्त्रेण नोदितान् पिबत्स्ताद्यामासु वानरा वानर्षभाः तत्स्तान् मुष्टिभिः पादैश्चूर्णयित्वा पपूर्मधु ततो दधिमुखः क्रुधः सुग्रीवस्य स मातुलः जगाम रक्षिभिः सार्धं यत्र राजा कपीश्वरः गत्वा तं वीददेव चिरकालाभिरक्षितम् नष्ट मधुवन् तेद्य कुमारेण हनूमता श्रुत्वा दधिमुखेनोक्त सुग्रीवो हृष्टमानसः दृष्ट्वा गतो न सन्देहः सीतापवन्नन्दनः नो चेन्धुवन् द्रष्टुं समर्थः को भवन्मयम् तत्रापि वायुपुत्रेण कृतकार्यं न संशयः श्रुत्वा सुग्रीववचन हृष्टो रामस्थमब्रवीत् किमुच्यते त्वया राजन् वचः सीताकथान्वितम् सुग्रीवस्त्वब्वीद्वाक्यं देवदृष्टावनिसुता हनुमत्प्रमुखाः सवे प्रविष्टा मधुकान्नं भक्षयन्ति स्म सकला ताड्यन्ति स्म रक्षिणः अकृत्वा देवकार्यं ते द्रष्टुं मधुवन्मम न समर्थास्ततो देवी दृष्टा सीतेति निश्चितम् रक्षिणो वो भयं मास्तु गत्वा ब्रूत ममाज्ञया वानराङ्गदमुखाननयध्वं ममान्तिकम् श्रुत्वा सुग्रीववचन गत्वा ते वायुवेगतः हनूमत्प्रमुखानुचुर्गच्छतेश्वर्शासनात् द्रष्टुमिच्छति सुग्रीवः सरामो लक्ष्मणान्वितः युष्मान्तीव हृष्टोस्ते त्वर्यन्ति महाबलाः तथेत्यम्बरमासाद्य ययुस्ते वानरोत्तमाः हनूमत् पुरस्कृत्य युवराजं तथाङ्गदम् रामसुग्रीवयोर्ग्रे निपेयतुर्भुवि सत्वरम् हनुमा राघवं प्राह दृष्टा सीता निराम्या साष्टार्ग प्रणिपत्याग्रे राम पश्चाधरीश्वरम् कुशलं प्राह राजेन्द्र जानकी त्वांशु चान्विता अशोकनिकाम्ध्ये शिंशपामूलमाश्रिता राक्षसीभिः परिवृता निराहारा कृशा प्रभो हा राम राम रामेति शोचति मलिनाम्बरा एकवेनी मया दृष्टा शनैराश्वासिता शुभा वृक्षशाखात्रे स्थित्वा सूक्ष्मरूपेण ते कथाम् जन्मारभ्य तवात्यर्थदण्डकागमन तथा दशान्नेन हर्न जानक्या रहिते त्वयि सुग्रीवेण यथा मैथिली कृत्वा वालिनिबहनम् मार्गणार्थ च वैदेह्या सुग्रीवेण विसजिताः महाबला महासत्त्वा हर्योजित्काश्नः गताः सर्वत्र सवे वै तत्रैको मिहागतः अहं सुग्रीव सचिवो दासोह राघवस्य हे दृष्टा यज्जानकी भाग्यात् प्रयासः फलितोऽद्य इत्युदीरितमाकर्ण्य सीता विस्फारिते क्षणा केन वा कर्णपीयूष श्रावितं मे शुभाक्षरम् यदि सत्यं तदायातु मद्दर्शनपतु सः
ततोह वानराकारः सूक्ष्मरूपेण जानकीं प्रणम्य प्राञ्जलिर्भूत्वा दूरादेव स्थितः प्रभो पृष्टोः सीतया कस्त्वमित्यादि बहुविस्तरम् मया सर्वं क्रमेण विज्ञापितमृदं पश्चान्मयार्पितं देव्यै भवदतार्गोल्यकृं तेन मामति विश्वस्ता वचन चेदं ब्रवीत् यथा दृष्टास्मि हनुमन् पीड्यमाना दिवानिशम् राक्षसीना तर्जनैस्तत्सर्वं कथये राघवे मयोक्त देवी रामपी त्वच्चिन्ताप्रिनिष्ठितः परिशोचित्यहोरात्रं त्वद्वार्तानाधिगम्य सः इदानीमेव गत्वाः स्थितेन रामाय ते ब्रुवे रामः श्रवणमात्रेण सुग्रीवेन सलक्ष्मणः वानरानीकपैः सार्धमागमिष्यति तेनैकं रावणः सकुल हत्वा नेष्यति त्वां स्वकं पुरम् अभिज्ञा देहि मे देवी यथा मां विश्वसेद् विभो इत्युक्ता सा शिरोरत्नं चूडापाशे स्थितं प्रियम् दत्वा काकेन यद्वृत् चित्रकूटगिरौ पुरा तद्भ्याश्रुपूर्णाक्षी कुशलं ब्रूहि राघवम् लक्ष्मण ब्रूहि मे किञ्चिदुरुक्तं भाषितं पुरा तत्क्षमस्वाज्ञभावन् भाषितं कुलनन्दन तार्येन मां यथा रामस्तथा कुरु कृपान्वितः इत्युक्त्वा रुदती सीता दुःखेन महतावृता मयाप्याश्वासिता राम वदता सर्वमेव ते ततः प्रस्थापितो राम त्वत्समीपमिहागतः तदागमनवेलायां शोकनिका प्रियाम् उत्पाट्य राक्षसांस्तत्र बहून् हत्वा क्षणार्धम् रावणस्य सुत हत्वा रावणेनाभिभाष्य च लङ्कां शेषतो दग्ध्वा पुनरागमक्षणात् श्रुत्वा हनुमतो वाक्यं रामोऽत्यन्तप्रहृष्टधीः हनुमंस्ते कृतकार्यं देवैरपि सुदुष्करम् उपकार न पश्यामि तव प्रत्युपकारिणः इदानीं ते प्रयच्छामि सर्वस्वं मम मारुते इत्यालिङ्ग्य समकृष्य गाढं वानरपोङ्गवम् सार्द्रनेत्रो रघुश्रेष्ठः परां प्रीतिं वाप्सः हनुमतमुवाचेदं राघवो भक्तवत्सलः परिर्भो हे मे लोके दुर्लभः परमात्मनः अत्स्त्वं मम भक्तोऽसि प्रियोऽसि हरपुङ्गव यत्पादपद्मयुगलं तुलसीदलाद्यैः सम्पूज्य विष्णुपदवीमतुला प्रयान्ति तेनैव किं पुनर्सौ परिरब्धमूर्ति रामेण वायुतनयः कृतपुण्यपुञ्जः इति श्रीमद्ध्यात्म रामायणे उमामहेश्वर संवादे सुन्दरकाण्डे 5मः सर्गः समाप्तमिदं सुन्दरकाण्डम्।